ॐ गजाननं भूतगणादिसेवितं कपित्थजम्बूफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नैष्कर्म्यसिद्ध्याख्यस्य ग्रन्थस्य उपोद्घातभागः इदानीं विचार्यमाणो वर्तते। तत्र आदौ अधिकारी उपपादितः। आब्रह्मस्तम्भपर्यन्तैः सर्वप्राणिभिः सर्वप्रकारस्यापि दुःखस्य स्वरसत एव जिहासितत्वात् तन्निवृत्त्यर्था प्रवृत्तिरस्ति स्वरसत एव इति। एतावत्पर्यन्तेन ग्रन्थेन अधिकारी निरूपितः, अधिकारी उपपादितः। अस्य ग्रन्थस्य अस्य प्रकरणस्य अधिकारी सम्भवति इति अधिकारी उपपादितः। ततः परम् अस्य ग्रन्थस्य विषयः प्रयोजनञ्च भवति इत्येतत् उपपाद्यते। दुःखस्य च देहोपादानैकहेतुत्वात् देहस्य च पूर्वोत्पचितधर्माधर्ममूलत्वात् अनुच्छित्तिः। अत्र अनुच्छित्तिः इतीदं पदम् उभयत्र सम्बध्यते। दुःखस्य च देहोपादानैकहेतुत्वात् अनुच्छित्तिः इति एकं वाक्यम्। देहोपादानैकहेतुत्वात् दुःखस्य अनुच्छित्तिः। दुःखं न निवर्तते, दुःखस्य उच्छेदो न भवति। कुतो न भवति इत्युक्ते देहोपादानं दुःखस्य हेतुः वर्तते। तस्मात् यावत्पर्यन्तं देहोपादानम् अस्ति तावत्पर्यन्तं दुःखम् अपि भवेत्। यद्यपि किञ्चित् दुःखं निवर्तेत, यत्किञ्चित् दुःखं कदाचित् निवर्तेत, किन्तु दुःखपरम्परायाः निवृत्तिः न भवति यावत्पर्यन्तं देहोपादानं वर्तते। देहोपादानम् इत्युक्ते देहे तादात्म्याभिमानः इत्यर्थः। देहे अहम् इति अभिमानः देहोपादानम् इत्यभिधीयते। अस्य व्याख्यानं पठामः। तत्र पूर्वपक्षिणा किञ्चित् चोदितमासीत्। तत् पूर्वस्मिन् पाठे अस्माभिः पठितमिति मन्ये। किं प्रीते
तस्य दूरवाणी म्यूट् स्थाप्यते, तूष्णीं स्थाप्यते सम्यक्। ननु आध्यात्मिकदुःखस्य तत्र तृतीये पृष्ठे व्याख्यानं पठ्यते। ननु आध्यात्मिकदुःखस्य आधिव्याधिप्रसवस्य आयुर्वेदविहितोपायैः आधिभौतिकस्य च शत्रुव्याघ्रादिजनितस्य अन्वयव्यतिरेकसिद्धतत्तत्साधनैः आधिदैविकस्य च अतिवायु अतिवर्षणादिनिमित्तस्य शान्तिकपौष्टिकादिना निवृत्तेः न दुःखनिवृत्तिः प्रकरणस्य प्रयोजनम् अन्यत एव सिद्धेः इत्याशङ्क्य। एवम् आशंका पूर्वपक्षिणा एवम् आशंक्यते। दुःखनिवृत्तिः अस्य प्रकरणस्य प्रयोजनं न भवितुमर्हति। वस्तुतः प्रयोजनं नाम किम्? प्रयोजनं प्रायः द्विविधं भवेत्। एकं दुःखनिवृत्त्याख्यं प्रयोजनं, दुःखनिवृत्तिरूपम् एकं प्रयोजनम्। अस्माभिः औषधादिकं स्वीक्रियते। औषधादिकं कुतः स्वीक्रियते इति चेत् दुःखनिवृत्त्यर्थम् औषधादिकं स्वीक्रियते। तस्मात् एकं प्रयोजनं दुःखनिवृत्तिरूपं भवति। न केवलं वेदान्तस्य अपि तु अस्माकं क्रियमाणानां सर्वेषामपि कार्याणां प्रयोजनं प्रायः द्विविधं भवति। प्रथमं दुःखनिवृत्तिरूपम्, अपरं सुखप्राप्तिरूपम्, आनन्दप्राप्तिरूपं द्वितीयं प्रयोजनं। वस्तुतः सिद्धान्तरीत्या वेदान्तस्य द्विविधमपि प्रयोजनं वर्तते। दुःखनिवृत्तिरूपम् एकं प्रयोजनं, सुखप्राप्तिरूपम् आनन्दप्राप्तिरूपम् अपरं प्रयोजनम्। एतद्द्वयम् अपि साधनान्तरेभ्यः एव सिद्ध्यति चेत् वेदान्तस्य प्रयोजनं न स्यात्। यदि साधनान्तरेभ्यः एव अस्माभिः दुःखनिवृत्तिरूपं प्रयोजनं सुखप्राप्तिरूपं प्रयोजनं च प्राप्यते चेत् महता आयासेन महता क्लेशेन चित्तशुद्ध्यादिकं सम्प्राप्य आचार्याणां सेवां विधाय वेदान्तस्य अध्ययनं वेदान्तस्य विचारः श्रवणादिकम् एतेषाम् अनुष्ठानं निरर्थकं स्यात्। कुतः अन्यान्येव बहूनि साधनानि सन्ति। औषधादिभिः आध्यात्मिकस्य दुःखस्य निवृत्तिः स्यात्। शिरोव्यथा वर्तते चेत् किञ्चित् औषधं स्वीक्रियताम्, तस्य निवृत्तिर्भवति। एवं कृत्वा साधनान्तरेभ्यः एव प्रयोजनं प्राप्यते। यत् वेदान्तस्य प्रयोजनं सिद्धान्तिना वेदान्तस्य प्रयोजनत्वेन यदभिमतं तत् साधनान्तरेभ्यः एव प्राप्यते इति चेत् वेदान्तस्य किमपि प्रयोजनं नास्ति। प्रयोजनं नास्ति चेत् इदं प्रकरणं किमर्थमारभ्यते?
प्रकरणं न आरम्भणीयम् इति पूर्वपक्षिणः आक्षेपः। तस्य आक्षेपस्य समाधानमिदानीमुच्यते। आत्यन्तिकदुःखनिवृत्तिलक्षणप्रयोजनस्य प्रकरणप्रतिपाद्यात्मविद्याव्यतिरिक्तसाधनान्तरासाध्यत्वं दर्शयति। इदानीम् अस्य आक्षेपस्य समाधानत्वेन सिद्धान्ती एवं प्रदर्शयति। किं यद्यपि तात्कालिकी दुःखनिवृत्तिर्वा तात्कालिकसुखप्राप्तिर्वा अन्येभ्यः साधनेभ्यः भवितुमर्हति, किन्तु आत्यन्तिकी दुःखनिवृत्तिः इत्युक्ते इतः परं दुःखम् एव नास्ति। यथा इतः परं कदाचिदपि दुःखमेव न स्यात्, तादृशी दुःखनिवृत्तिः आत्यन्तिकी दुःखनिवृत्तिरित्युच्यते। तात्कालिकी दुःखनिवृत्तिः सुषुप्तावपि भवति। सुषुप्तावपि कस्यापि दुःखं नास्ति, सुखम् एव प्रायः सर्वो जनः शेते, निद्राति, स्वपिति। तस्मात् तात्कालिकी दुःखनिवृत्तिरस्माभिः पौनःपुन्येन अनुभूयते, किन्तु यदि आत्यन्तिकी दुःखनिवृत्तिः अस्माभिरिष्यते तर्हि तस्य आत्मज्ञानं विहाय अन्यत् किमपि साधनं नास्ति। आत्मज्ञानातिरिक्तं साधनम् आत्यन्तिक्याः दुःखनिवृत्तेः नास्ति इत्येतत् प्रदर्श्यते। आत्यन्तिकदुःखनिवृत्तिलक्षणप्रयोजनस्य आदौ एतत् प्रदर्श्यते। ततः परम् आत्यन्तिकसुखप्राप्तिः अपि आत्मज्ञानं विहाय अन्येन साधनेन न भवति इति अग्रे प्रदर्श्येत। इदानीं दुःखनिवृत्तिरूपं वेदान्तस्य प्रयोजनम् उपपाद्यते। आत्यन्तिकदुःखनिवृत्तिलक्षणप्रयोजनस्य प्रकरणप्रतिपाद्य आत्मविद्याव्यतिरिक्तसाधनान्तर असाध्यत्वं दर्शयति। आत्मविद्याव्यतिरिक्तसाधनेन ईदृशी दुःखनिवृत्तिः साध्या नास्ति इत्येतत् प्रदर्श्यते। तत्र परम्परया दुःखस्य कारणमुच्यते। दुःखस्य च देहोपादानैकहेतुत्वात् दुःखस्य च इत्यादिना अशेषपुरुषपरिसमाप्तिरित्यन्तेन ग्रन्थेन एतावता ग्रन्थेन अशेषपुरुषार्थपरिसमाप्तिः इति अग्रे वर्तते, 6 पृष्ठे वर्तते अस्मिन् ग्रन्थे। एतावत्पर्यन्तेन ग्रन्थसन्दर्भेण एतदुपपाद्यते। देहस्य च देहोपादानैकहेतुत्वात् देहस्य च पूर्वोपचितधर्माधर्ममूलत्वादनुच्छित्तिः। अस्य व्याख्यानं पठामः। देहस्य इत्युक्ते कार्यकारणसङ्घातलक्षणस्य। अत्र देहः इत्यनेन स्थूलशरीरमात्रं नाभिप्रेतं, किन्तु कार्यकरणसङ्घातः इत्युक्ते स्थूलशरीरं सूक्ष्मशरीरं शरीरद्वयम् अभिप्रेतं भवति।
शरीरद्वयं कार्यभूतं शरीरद्वयं कारणशरीरं तु अग्रे भवति, तत्तु अग्रे उच्यते। इदानीं कार्यकरणसङ्घातलक्षणस्य लक्षणस्य देहस्य इत्युक्ते स्थूलशरीरं सूक्ष्मशरीरं च स्वीकार्यम्। एतद्द्वयम् अपि दुःखस्य हेतुर्भवति। तस्य उपादानं देहस्य उपादानं देहोपादानं षष्ठी तत्पुरुषः। एतत् सर्वं व्याख्याने स्पष्टीभवति। अत्र देहस्य उपादानं तत्र मूले कथं समासः करणीयः इत्येतदस्माभिर्व्याख्याने द्रष्टव्यम्। उपादानं देहस्य उपादानं नाम किम्? अहं मम ग्रहः, अहं मम इत्यभिमानः, अहम् इति अभिमानः, मम इति अभिमानः, एतद्द्वयम् अपि देहोपादानशब्देन गृह्यते। कदाचिदस्माकम् अहम् इति अभिमानो भवति। वस्तुतः सूक्ष्मशरीरे प्रायः अस्माकम् अहम् इति अभिमानो भवति। स्थूलशरीरे कदाचित् अहम् इति अभिमानोऽपि भवति, किन्तु अस्माभिः प्रायः अहं स्थूलशरीरम् इति न व्यवह्रियते, अहं शरीरम् इत्यस्माभिर्न व्यवह्रियते। तर्हि कथं व्यवह्रियते? मम शरीरम् इति। मम शरीरम् इत्येव ममत्वाभिमानपूर्वकम् एव अस्मिन् शरीरे व्यवहारो भवति यदा मम शरीरम् इति वदामः। किन्तु कदाचित् अन्येन केनचित् प्रकारेण अहम् इत्यभिमानोऽपि भवति अस्मिन् स्थूले शरीरे एव। तत् कथं? यदा अहं मनुष्यः इति वदामः तदा अहम् अभिमानो भवति। यदा अहं मनुष्यः इति वदामः तदा अस्मिन्नेव शरीरे अहम् इति अभिमानो भवति। वस्तुतः मनुष्यः कः? शरीरमेव खलु। स्थूलशरीरस्य मनुष्यत्वं तु स्थूलशरीरस्य धर्मः। तस्मात् यदा अहं मनुष्यः इति वदामः तदा अस्माभिः स्थूलशरीरे अहम् इति अभिमन्यते। किन्तु अहं शरीरम् इति प्रायः न व्यवहरामः। तादृशः अभिमानः अस्माकं न भवति। तदा मम इत्येव अभिमानो भवति। एवं कृत्वा कदाचित् अहम् इत्यभिमानोऽपि भवति, कदाचित् केनचित् प्रकारेण मम इत्यभिमानोऽपि भवति इति कृत्वा अहं मम ग्रहः इति तस्य व्याख्यानं। देहोपादानशब्दस्य इदं व्याख्यानं। स एव मुख्यः हेतुः यस्य तत् दुःखं देहोपादानैकहेतुः। देहोपादानम् एकः हेतुः यस्य तत् देहोपादानहेतुकम् देहोपादानैकहेतुः इति बहुव्रीहिसमासः। अत्र एकशब्दस्य अर्थः मुख्यः इति। एकशब्देन एकत्वसंख्यानविवक्षिता, किन्तु मुख्यार्थे एकशब्दः प्रयुक्तः। अन्येपि हेतवः सन्ति, दुःखस्य अन्येपि हेतवः सन्ति। देहोपादानम् एव दुःखस्य हेतुरिति न, तस्य अन्येपि हेतवः सन्ति। किन्तु तस्य मुख्यः हेतुः
देहोपादान। एकशब्दस्य अनेके अर्थाः सन्ति। एकः इत्युक्ते कदाचित् संख्यार्थे एकशब्दः प्रयुज्यते, कदाचित् एके एके इत्युक्ते केचित् इत्यर्थे अपि एकशब्दः प्रयुज्यते कदाचित्। अत्र मुख्यार्थे एकशब्दः प्रयुक्तो वर्तते इति विशेषः। देहोपादानैकहेतुः इति बहुव्रीहिसमासः। देहोपादानैकहेतुः इति दुःखस्य विशेषणं। दुःखं देहोपादानैकहेतुः। तस्य भावः तत्त्वं, तस्य भावः देहोपादानैकहेतुत्वं। तस्मात् देहोपादानैकहेतुत्वात् इति विग्रहवाक्यम्। दुःखस्य अनुच्छित्तिरिति वक्ष्यमाणेन सम्बन्धः। अत्र दुःखस्य इत्यस्य पदस्य अनुच्छित्तिः इत्यनेन सम्बन्धः, अन्वयः। तस्मात् देहोपादानैकहेतुत्वात् दुःखस्य अनुच्छित्तिः इत्यन्वयः करणीयः। किम्? इदं तृतीये पृष्ठे चतुर्थे पृष्ठे च वर्तते। अस्मिन् ग्रन्थे इत्युक्ते दक्षिणामूर्तिमठेन प्रकाशिते ग्रन्थे एतत् पुस्तकं वर्तते किं भवत्याः? नास्ति? तर्हि किं पुस्तकमस्ति? तदेव खलु, मया तदेव प्रेषितं वर्तते। तत्र व्याख्यानेन सह व्याख्यानं वर्तते, हिन्दीभाषायाम् अनुवादोऽपि वर्तते, हिन्दीव्याख्यानमपि वर्तते। तदेव पुस्तकं खलु? तस्मिन् पुस्तके तत्र चतुर्थे पृष्ठे वर्तते। चतुर्थे पृष्ठे व्याख्याने प्रथमा पङ्क्तिः दृश्यताम्। प्रथमा पङ्क्तिर्दृश्यताम्। प्राप्तं किम्? तत्र इदानीं तृतीया पङ्क्तिः, तत्र तृतीया पङ्क्तिः व्याख्याने। अत्र अयम् अभिसन्धिः। अत्र अभिसन्धिः इत्युक्ते अभिप्रायः। आचार्याणां कः अभिप्रायः इत्येतदुच्यते। सत्यपि देहे यद्यपि कदाचित् किञ्चित् दुःखं निवर्त्यमानम् उपलभ्यते, देहे सत्यपि कदाचित् दुःखं निवर्तते। दुःखं कदापि न निवर्तते इति नास्ति। देहाभिमानिनाम् अपि अस्मादृशां जनानां दुःखं कदाचित् निवर्तमानो दृश्यते। कथं? यथा कदाचित् मम शिरोवेदना आसीत् इति चिन्त्यताम्। कदाचित् मम शिरोव्यथा आसीत्, शिरोवेदना आसीत्, तदा मया औषधं स्वीकृतम्। औषधस्य प्रभावेण तद्दुःखं निवृत्तम्। इदानीं मम शिरोव्यथा नास्ति, शिरोवेदना इदानीं मम नास्ति, निर्गता, नष्टा वर्तते। किन्तु अस्य शिरोवेदनारूपस्य दुःखस्य निवृत्तिः
आत्यन्तिकी दुःखनिवृत्तिर्न भवति। कुतः? इतः अग्रेपि अन्यत् दुःखं भविष्यति इति कृत्वा तत् आत्यन्तिकी दुःखनिवृत्तिर्न भवति। कदाचित् कस्यचित् दुःखस्य निवृत्तिः स्यात्। सत्यपि देहे कदाचित् कस्यचित् दुःखस्य निवृत्तिः स्यात्, किन्तु आत्यन्तिकी दुःखनिवृत्तिः देहोपादाने सति न भवितुमर्हति। निवर्त्यमानम् उपलभ्यते, तथापि समानाधिकरण दुःखान्तरप्रागभाव असमानकालीन दुःखनिवृत्तिः देहोपादाने सति समानाधिकरण दुःखान्तरप्रागभावासमानकालीन दुःखनिवृत्तेः देहोपादाने सति असंभवात् न तन्निवृत्तिरुपायान्तरसाध्येति। अत्र न इति अपेक्ष्यते। न तन्निवृत्तिः उपायान्तरसाध्या इति। न इति लुप्तो वर्तते, तदपेक्षते। न तन्निवृत्तिरुपायान्तरसाध्या इति। अत्र आत्यन्तिकी दुःखनिवृत्तिः इत्यनेन किं विवक्षितम् इत्येतदुच्यते। समानाधिकरण दुःखान्तरप्रागभाव असमानकालीन दुःखनिवृत्तिः आत्यन्तिक दुःखनिवृत्तिः। एतदवगन्तव्यं। यथा मया दृष्टान्तः प्रदर्शितः। मम पूर्वं शिरोवेदना आसीत्, इदानीं तद्दुःखं नष्टं। शिरोवेदनारूपं दुःखम् इदानीं नास्ति, नष्टं वर्तते। तस्मात् इदानीं दुःखनिवृत्तिः अस्ति। शिरोवेदनारूपस्य दुःखस्य निवृत्तिः इदानीम् अभवत्, इदानीम् अस्ति। किन्तु इतः अग्रे मम अन्यत् दुःखं भविष्यति वा न वा? अन्यत् दुःखं भविष्यति। श्वः वा परश्वो वा वार्धक्ये वा कदाचित् अन्यत् दुःखं भविष्यत्येव। प्रारब्धहेतोः अन्यत् दुःखं भविष्यति। इदानीं न स्यात्, किन्तु भविष्यति। दुःखं भविष्यति इत्युक्ते इदानीं दुःखस्य प्रागभावः अस्ति। इदानीं मयि दुःखस्य प्रागभावो वर्तते। यथा मृदि घटे भविष्यति इत्युक्ते तत्र मृदि घटप्रागभावः अस्ति। मृदि घटो भविष्यति इत्युक्ते मृदि घटस्य प्रागभावः अस्ति। इदानीं प्रागभावः अस्ति। वर्तमाने काले घटस्य प्रागभावः अस्ति इत्युच्यते। तथैव यदि मम दुःखं भविष्यति इति चेत् इदानीं मयि दुःखस्य प्रागभावो वर्तते। अस्मिन् काले मयि दुःखनिवृत्तिरस्ति। दुःखनिवृत्तिरित्युक्ते दुःखाभावः। मयि दुःखाभावः अस्ति। निवृत्तिरित्युक्ते वस्तुतः प्रध्वंसाभावः। दुःखस्य निवृत्तिरित्युक्ते दुःखस्य प्रध्वंसाभावः। इदानीं मयि दुःखनिवृत्तिरस्ति, किन्तु दुःखस्य प्रागभावोऽप्यस्ति। यदा दुःखस्य निवृत्तिरस्ति तदैव दुःखस्य प्रागभावः अप्यस्ति। कीदृशस्य दुःखस्य? तस्य पूर्वस्य दुःखस्य न, दुःखान्तरस्य प्रागभावः।
यत् अन्यद् दुःखम् अग्रे भविष्यति तस्य प्रागभावः इदानीं मम अस्ति इति कृत्वा इयं दुःखनिवृत्तिः दुःखप्रागभावसमानकालीना भवति। दुःखप्रागभावसमानकालीना मम दुःखनिवृत्तिः। इदानीं या शिरोवेदना नास्ति, नष्टा अस्ति, तादृशी सा दुःखनिवृत्तिः दुःखप्रागभावसमानकालीना वर्तते। तस्मात् दुःखप्रागभाव असमानकालीना दुःखनिवृत्तिः इयं दुःखनिवृत्तिर्न। अस्माभिः किम् अपेक्ष्यते? इतः अग्रे दुःखं मा भूदिति। इतः अग्रे दुःखं मा भूत्, भविष्यति मम दुःखमेव मा भूत् इति चेत् दुःखस्य प्रागभावः अपि न स्यादिति अस्माकम् अपेक्षा वर्तते। इदानीं दुःखस्य प्रागभावोऽपि न स्यात्। इदानीं दुःखस्य निवृत्तिरपि जाता, अपि च दुःखस्य प्रागभावोऽपि नास्ति। यदि भविष्यति दुःखमेव न भवति तर्हि इदानीं तस्य दुःखस्य प्रागभावोऽपि नास्ति इति कृत्वा तादृशी दुःखनिवृत्तिः दुःखप्रागभाव असमानकालीना दुःखनिवृत्तिर्भवति। यस्याः दुःखनिवृत्तेः अनन्तरं दुःखान्तरं नोदेति तादृशी दुःखनिवृत्तिः दुःखप्रागभाव असमानकालीना दुःखनिवृत्तिर्भवति। वस्तुतः मोक्षः नाम दुःखप्रागभाव असमानकालीना दुःखनिवृत्तिः। अवगतमिति मन्ये। स्वामिनाथ अवगम्यते खलु? मोक्षः नाम दुःखप्रागभाव असमानकालीना दुःखनिवृत्तिः इति लक्षणं क्रियताम्। किन्तु अत्रापि दोषो वर्तते। यदि दुःखप्रागभाव असमानकालीना दुःखनिवृत्तिः मोक्षः इत्येतावन्मात्रमुच्यते चेत् बहुषु मुक्तेषु यः मोक्षो वर्तते तेषु अस्य लक्षणस्य अव्याप्तिः स्यात्। तत् कथमित्युक्ते मया मोक्षः प्राप्तः इति चिन्त्यताम्। मया मोक्षः प्राप्तः इति चेत् मम या दुःखनिवृत्तिर्जाता सा दुःखनिवृत्तिः दुःखप्रागभाव असमानकालीना भवति वा? मम इतः परम् अन्यद् दुःखं न स्यात्। किन्तु अन्यस्य कस्यचित् इतः परं दुःखं भवेत् खलु? अन्यः बद्धो वर्तते। अहं मुक्तश्चेत् सर्वेपि मुक्ताः इति न। अन्यः कश्चन बद्धो वर्तते। इदानीं मया बहुजीववादम् आश्रित्य इदमुच्यते। एकजीववादे एतावत्पर्यन्तं लक्षणम्, एतावन्मात्रं लक्षणं पर्याप्तं भवति। एकजीववादे दुःखप्रागभावासमानकालीना दुःखनिवृत्तिः मोक्षः इत्येतावन्मात्रेण लक्षणेन इत्येतावन्मात्रं लक्षणं पर्याप्तं भवति। किन्तु अनेकजीववादे एतावल्लक्षणं पर्याप्तं न भवति। कुतः? यदि अहं मुक्तः अन्येपि बद्धाः सन्ति, अन्यः कोऽपि बद्धो वर्तते, मम दुःखनिवृत्तिः यदा मम दुःखनिवृत्तिर्जाता
मया मोक्षः प्राप्तः इत्युक्ते मम दुःखनिवृत्तिर्जाता। मम इतः परं दुःखं न स्यात्, किन्तु अन्यस्य बद्धस्य इतः परम् अपि दुःखं भवेत् इत्युक्ते इदानीं तस्य दुःखप्रागभावो वर्तते। तस्य दुःखस्य प्रागभावः इदानीमपि वर्तते, अस्मिन् काले अप्यस्ति इति कृत्वा मम दुःखनिवृत्तिः दुःखप्रागभाव असमानकालीनदुःखनिवृत्तिर्न भवति। कुतः? तस्य यः दुःखप्रागभावो वर्तते तत्समानकालीना भवति मम दुःखनिवृत्तिः। तस्मात् आचार्यैः तादृश्याः अव्याप्तेः परिहारार्थं समानाधिकरणपदम् अत्र निवेशितं वर्तते अस्मिन् लक्षणे। समानाधिकरणम् इत्युक्ते मम यः दुःखप्रागभावो वर्तते मम यः दुःखप्रागभावः तत्समानाधिकरण मम दुःखनिवृत्तिः। न तदसमाना मम यः दुःखप्रागभावः वर्तते समानाधिकरण दुःखान्तरप्रागभाव असमानकालीन दुःखनिवृत्तिः इत्युक्ते दुःखप्रागभाव असमानकालीनत्वं यदुच्यते तत् समानाधिकरण दुःखप्रागभाव असमानकालीनत्वं स्यात्। इत्युक्ते असमानाधिकरण दुःखप्रागभाव समानकालीनत्वं वर्तते चेदपि तत्र दोषो नास्ति। अवगम्यते किम्? स्पष्टीकरोमि। इत्युक्ते अन्यः यदि मम दुःखनिवृत्तेः मम दुःखनिवृत्तिरित्युक्ते दुःखनिवृत्तेः अधिकरणं किम्? अहं मुक्तः, दुःखनिवृत्तेः अधिकरणम्। यदि मम एव अग्रे दुःखं भविष्यति तर्हि किं स्यात्? मम दुःखप्रागभावः स्यात्। इत्युक्ते दुःखप्रागभावः अपि मयि वर्तते इति कृत्वा दुःखप्रागभावस्य अधिकरणं किम्? अहमेव। इदानीं किं जातं? दुःखनिवृत्तेः अधिकरणम् अहम्, दुःखप्रागभावस्यापि अधिकरणम् अहम्, मम आत्मा अहम् इति कृत्वा दुःखनिवृत्तेः दुःखप्रागभावस्य च सामानाधिकरण्यं जातम्। यदि दुःखनिवृत्तिर्मयि वर्तते किन्तु दुःखप्रागभावः अन्यस्मिन् वर्तते, अहं मुक्तश्चेत् मयि दुःखप्रागभावो नास्ति, दुःखप्रागभावः अन्यस्मिन् अस्ति। तदा किं स्यात्? दुःखनिवृत्तेः दुःखप्रागभावस्य च सामानाधिकरण्यं नास्ति, व्यधिकरण्यं भवति। व्यधिकरण्यं न, वैयधिकरण्यम् इति समीचीनं पदं। वैयधिकरण्यं, व्यधिकरणं वैयधिकरण्यं भवति। तदेवात्र उक्तम्।
समानाधिकरण दुःखांतर प्रागभाव असमानकाली दुःख निवृत्तेः इत्युक्ते समानाधिकरण दुःख प्रागभाव कालीना दुःख निवृत्तिर्नास्ति। समानाधिकरण दुःख प्रागभाव दुःखांतर प्रागभाव असमानकालीना दुःख निवृत्तिरिति। यः दुःखांतर प्रागभावः अस्ति मोक्षदशायामपि अनेक जीववादे यदि अहम एकः मुक्तः तदा मम दुःख प्रागभाव मम दुःख निवृत्तेः दुःखांतर प्रागभाव समानकालीनत्वं वर्तते। कथम्? अन्यस्य दुःखांतर प्रागभावो वर्तते खलु। अन्यस्य यः दुःखांतर प्रागभावः तत् समानकालीनत्वं मम दुःख निवृत्तेरस्ति। किन्तु समानाधिकरण दुःख प्रागभाव समानकालीनत्वं नास्ति। समानाधिकरण दुःख प्रागभाव समानकालीनत्वम् इत्युक्ते मयि यः दुःख प्रागभाव वर्तते तत् समानकालीनत्वं स्यात्, तत् इदानीं मयि नास्ति। तस्मादहं मुक्तः इति वक्तुं शक्यते। तदानीं किं स्यात्? यद्यपि अन्यस्य दुःख प्रागभावः इदानीम् अस्ति तथापि क्लेशो नास्ति। व्यधिकरणः दुःख प्रागभावः इदानीमपि स्यात्, तदापि चिन्ता नास्ति, तत्र लक्षणं समन्वयति। किम्? समानाधिकरण दुःखांतर प्रागभाव असमानकालीन दुःख निवृत्तेः। अवगतं खलु? स्पष्टम्? भूयोपि वक्तव्यं किम्? स्पष्टम्। ईदृशी या दुःखनिवृत्तिर्वर्तते तस्याः दुःखनिवृत्तेः देहोपादाने सति असंभवात्। यावत्पर्यन्तं देहोपादानं भवति तावत्पर्यन्तम् ईदृशी दुःखनिवृत्तिर्न भवति। कस्यचित् दुःखनिवृत्तिः स्यात्, किन्तु तस्यां दुःखनिवृत्तौ अपि समानाधिकरण दुःखप्रागभावः स्यात्। सामानाधिकरण्येन तादृशी दुःखनिवृत्तिर्नापेक्षिता। अस्माभिस्तु ईदृशी दुःखनिवृत्तिरपेक्षिता या समानाधिकरण दुःखांतर प्रागभाव असमानकालीना स्यात्। इयमेव आत्यन्तिकी दुःखनिवृत्तिरित्युच्यते। इत्युक्ते इतः परं मम दुःखं नास्ति, तादृशी दुःखनिवृत्तिः। सति असंभवात् न तन्निवृत्तिरुपायान्तर साध्या। तस्मात् तन्निवृत्तिः इत्युक्ते तादृशी दुःखनिवृत्तिः, ईदृशी दुःखनिवृत्तिः, दुःखस्य आत्यन्तिकी निवृत्तिः उपायान्तर साध्या न भवति। दुःखस्य च मूले पठ्यताम् तृतीये पृष्ठे दुःखस्य च देहोपादानैकहेतुत्वात् देहस्य च पूर्वोपचितधर्माधर्ममूलत्वात् अनुच्छित्तिः। देहोपादानं दुःखस्य हेतुः। तर्हि देहोऽपि नश्यति चेत्
यदा देहः नश्यति तदा दुःखं गच्छेत्, दुःखं निर्गच्छेत्। एवमपि नास्ति। कुतः? देहस्यापि अन्यत् कारणं वर्तते, देहस्यापि हेतुर्वर्तते। यावत्पर्यन्तं देहोपादानस्य हेतुः स्थास्यति तावत्पर्यन्तं देहोपादानम् अपि न नश्यति, देहोपादानम् अपि न उच्छिद्यते, उच्छेदं प्राप्नुयात्। देहस्य च पूर्वोपचितधर्माधर्ममूलत्वात् अनुच्छित्तिः, अत्रापि अनुच्छित्तिः इति सम्बध्यते। पूर्वोपचितधर्माधर्ममूलत्वात्, यौ धर्माधर्मौ अस्माभिः पूर्वम् उपचितौ, पूर्वं सम्पादितौ। धर्माधर्मौ इत्युक्ते पुण्यपापे पापरूपे कर्मणि अस्माभिः पूर्वं सम्पादिते स्तः। एतौ धर्माधर्मौ देहस्य मूलौ भवतः। इत्युक्ते यावत्पर्यन्तं धर्मो वा अधर्मो वा भवति, धर्माधर्मौ स्तः, तावत्पर्यन्तं देहोपादानम् अपि तिष्ठति, देहे अहं ममेत्यभिमानोऽपि तिष्ठति। तस्मात् अनुच्छित्तिः, यावत्पर्यन्तं देहस्य देहोपादानस्य हेतुभूतौ धर्माधर्मौ स्तः तावत्पर्यन्तं देहोपादानस्यापि उच्छित्तिर्न भवति। तर्हि धर्माधर्मौ अपि भोगेन नश्यतः। यदा अस्माभिः प्रारब्धं भुज्यते तदा धर्माधर्मौ नश्यतः। धर्माधर्मयोः क्षीणयोः सत्योः देहोपादानम् अपि न स्यात्, देहोपादानस्यापि निवृत्तिः स्यात्, तदा दुःखस्यापि निवृत्तिः स्यात् इति चिन्त्यते चेत् तस्यापि तथा निवृत्तिर्न भवति। यद्यपि यत्किंचित् धर्माधर्मौ केषाञ्चित् धर्मस्य कस्यचित् धर्मस्य अधर्मस्य च निवृत्तिः भवति, तथापि धर्माधर्मसमूहस्य धर्माधर्मसन्तानस्य निवृत्तिर्न भवति। कथं? तयोश्च विहितप्रतिषिद्धकर्ममूलत्वादनिवृत्तिः। धर्माधर्मौ तयोः मूलं किञ्चिदन्यद्वर्तते, तयोरपि हेतुः किञ्चिदन्यद्वर्तते। तत्किं? विहितप्रतिषिद्धे कर्मणि। अत्र बहुवचनं स्वीक्रियताम्। विहितप्रतिषिद्धकर्माणि धर्माधर्माणां मूलं भवति। तस्मात् यावत्पर्यन्तम् अस्माभिः विहितप्रतिषिद्धे कर्मणि अनुष्ठीयेते तावत्पर्यन्तं धर्माधर्मयोरपि क्षयो न भवति। अत्र व्याख्यानं पठ्यताम्। एवमपि धर्माधर्मयोः उपभोगेनोपक्षये कारणाभावात् देहसन्तानस्यापि विच्छेदो भविष्यतीति। एवमपि इत्युक्ते देहस्य धर्माधर्ममूलत्वे अपि धर्माधर्मयोः उपभोगेन उपक्षये यदा धर्माधर्मयोः भोगेन उपक्षयो भवति तदा
कारणाभावात् देहस्य कारणाभावात् देहोपादानस्य कारणाभावात् देहसन्तानस्यापि विच्छेदो भविष्यति। न केवलम् एकस्य देहस्य किन्तु देहसन्तानस्य इत्युक्ते एतस्मात् देहादूर्ध्वम् अन्यः देहः प्राप्यते, तस्मादूर्ध्वम् अन्यः देहः इति देहसन्तानस्य देहसन्ततेः क्षयो भवति इति पूर्वपक्षी चिन्तयति। विच्छेदो भविष्यति इति तत्र सिद्धान्ती एवं ब्रूते, देहसन्तानस्य क्षयः तथा न भवति। कुतः? यद्यपि केषाञ्चित् धर्माधर्माणां क्षयो भवति, तथापि धर्माधर्मसन्तानस्य क्षयः न भवितुमर्हति। कुतः? तयोरपि धर्माधर्मयोः विहितप्रतिषिद्धेये कर्मणि यजनब्रह्महननादि व्यापारलक्षणे तज्जन्यत्वात् तयोस्थितौ न तन्निवृत्तिः इत्यर्थः। तयोरपि धर्माधर्मयोः, यौ धर्माधर्मौ स्तः तयोः अपि विहितप्रतिषिद्धेये कर्मणि, अत्र क्रमेण विभागो द्रष्टव्यः। विहितं कर्म धर्मस्य मूलं भवति, निषिद्धं कर्म अधर्मस्य मूलं भवति इति विभागः करणीयः। यजनब्रह्महननादिव्यापारलक्षणे तत्र दृष्टान्तः उपस्थाप्यते। विहितं कर्म इत्युक्ते यजनादिकं, यजनं नाम यज्ञः। तत्र टिप्पण्यां किं लिखितम्? अहरः सन्ध्यामुपासीत इत्यादीनि विहितानि कर्माणि यजनपदार्थः। यजनम् इत्युक्ते विहितानि कर्माणि। संध्यावन्दनादीनि यजनशब्देन उच्यन्ते। ब्राह्मणो न हन्तव्यः कलञ्जन्न भक्षयेदित्यादीनि प्रतिषिद्धानि श्रुतिप्रमाणात्। प्रतिषिद्धानि कर्माणि कानि इति चेत्, यानि कर्माणि श्रुत्या निषिद्धानि सन्ति तानि प्रतिषिद्धानि कर्माणि इत्युच्यन्ते। ब्राह्मणो न हन्तव्यः, ब्रह्महननं श्रुत्या इत्थं प्रतिषिद्धं वर्तते अनेन वाक्येन, ब्राह्मणो न हन्तव्यः इति। तस्मात् ब्रह्महननं, ब्राह्मणहननं प्रतिषिद्धं कर्म। कलञ्जन्न भक्षयेत्, सुरां न पिबेत् इत्यादीनि प्रतिषिद्धानि कर्माणि सन्ति। तज्जन्यत्वात्, धर्माधर्मयोः तज्जन्यत्वात् इत्युक्ते विहितप्रतिषिद्धकर्मजन्यत्वात् तयोः स्थितौ, विहितप्रतिषिद्धकर्मणोः स्थितौ न तन्निवृत्तिः, धर्माधर्मनिवृत्तिः न भवति। तस्मात् देहोपादानस्यापि निवृत्तिर्न भवति इत्यर्थः। इदानीं स्थापयामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।